मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् शम्भुः मङ्गलं वृषभध्वजः मङ्गलं पार्वतीनाथः मङ्गलाय तनोहरः मङ्गलं भगवान् दन्ती मङ्गलं मूषकप्रियः मङ्गलं पार्वतीपुत्र मङ्गलं गणनायक मङ्गला भगवती देवी मङ्गला सिंहवाहिनी मङ्गला च जगद्धात्री मङ्गलायै नमो नमः मङ्गलं कौसलेन्द्राय महनीय गुणाब्धये चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम् मङ्गलं लक्ष्मणभ्राता मङ्गलं जानकीश्वरः मङ्गलं शुभदो रामः मङ्गलं हनुमतप्रियः मङ्गलं परमानन्दो मङ्गलं परमेश्वरः मङ्गलं श्रीपद्मनाभो मङ्गलं पद्मलोचनः मङ्गलं करुणासिन्धुः मङ्गलं विश्वपालकः मङ्गलं सच्चिदानन्दो मङ्गलं जगदीश्वरः मङ्गलं श्रीरङ्गनाथो मङ्गलं पुरुषोत्तमः मङ्गलं कमलाकान्तो मङ्गलं भक्तवत्सलः मङ्गलं भगवान् कृष्णो मङ्गलं विश्वजीवनः मङ्गलं माधवे धीरो मङ्गलं धरणीधरः मङ्गलं राधिकाकान्तो मङ्गलं देवकीसुतः मङ्गलं देवदेवेशः मङ्गलं भक्तपालकः मङ्गलं बदरीनाथः मङ्गलं करुणाकरः मङ्गलं श्रीमुक्तिनाथः मङ्गलं सर्वनायकः मङ्गलं बदरीनाथः मङ्गलं करुणाकरः मङ्गलं श्रीमुक्तिनाथः मङ्गलं सर्वनायकः।